प्रियमित्राणि, नमो नमः। अष्टमकक्षायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् एकादशपाठस्य द्वितीयं भागं पठिष्यामः। पाठस्य नाम अस्ति सावित्रीबाई फुले इति। पाठस्य प्रथमे भागे अस्माभिः पाठस्य वाचनेन सह महाराष्ट्रस्य प्रथमायाः महिला शिक्षिकायाः सावित्रीबाई फुले महोदयायाः विषये किञ्चित् पठितम्। पाठस्य अस्मिन् भागे सावित्र्याः सम्पूर्णं जीवनपरिचयं जानीमः। अधुना अग्रिमं वाक्यं पश्यामः। तस्याः माता लक्ष्मीबाई, पिता च खण्डोजी इति अभिहितौ। 9 वर्षदेशीया सा ज्योतिबा फुले महोदयेन परिणीता। अधुना शब्दार्थान् पश्यन्तु। तस्याः इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं, षष्ठीविभक्तिः एकवचनं च अस्ति, अर्थात् सावित्र्याः। माता इत्यत्र मातृ इति ऋकारान्तस्त्रीलिङ्गशब्दः प्रथमाविभक्तिः एकवचनं च वर्तते। अम्बा इत्यर्थः। लक्ष्मीबाई इति संज्ञापदं वर्तते। पिता इत्यत्र पितृ इति ऋकारान्तपुल्लिङ्गशब्दः प्रथमाविभक्तिः एकवचनं च वर्तते। जनकः इत्यर्थः। खण्डोजी इत्यत्र खण्डोजी इति ईकारान्तपुल्लिङ्गशब्दः प्रथमाविभक्तिः एकवचनं च वर्तते। खण्डोजी इति संज्ञापदम् अस्ति। इति एतत् अव्ययपदं वर्तते। एवम् अथवा इत्थम् इत्यर्थः। अभिहितौ इत्यत्र अभिहित इति अकारान्तपुल्लिङ्गशब्दः प्रथमाविभक्तिः द्विवचनम् अस्ति। कथितौ इत्यर्थः। 9 वर्षदेशीया इत्यत्र 9 वर्षदेशीया इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमाविभक्तिः एकवचनं च वर्तते, अर्थात् 9 वर्षस्य। सा इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं, प्रथमाविभक्तिः एकवचनं च अस्ति, अर्थात् सावित्री। ज्योतिबा फुले महोदयेन इत्यत्र ज्योतिबा फुले महोदय इति अकारान्तपुल्लिङ्गशब्दः तृतीयाविभक्तिः एकवचनं च वर्तते। ज्योतिबा फुले महोदयद्वारा इत्यर्थः। परिणीता इत्यत्र परि उपसर्गः, नी धातुः, क्त प्रत्ययः। परिणीता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमाविभक्तिः एकवचनं च वर्तते। विवाहिता इत्यर्थः। अधुना प्रश्नोत्तरमाध्यमेन वाक्यस्य भावम् अवगच्छामः। अभिहितौ अर्थात् कथितौ। कौ अभिहितौ? माता पिता च अभिहितौ। कौ माता पिता च अभिहितौ? माता लक्ष्मीबाई, पिता च खण्डोजी इति अभिहितौ। कस्याः माता लक्ष्मीबाई, पिता च खण्डोजी इति अभिहितौ? तस्याः अर्थात् सावित्र्याः माता लक्ष्मीबाई, पिता च खण्डोजी इति अभिहितौ।
परिणीता अर्थात विवाहिता। का परिणीता? सा परिणीता। अत्र सा इति पदं कस्याः कृते प्रयुक्तम्? अत्र सा इति पदं सावित्र्याः कृते प्रयुक्तम्। कति वर्षीया सा परिणीता? 9 वर्षदेशीया सा परिणीता। 9 वर्षदेशीया सा केन परिणीता? 9 वर्षदेशीया सा ज्योतिबा फुले महोदयेन परिणीता। अधुना अग्रिमं वाक्यं पश्यामः। सोऽपि तदानीं 13 वर्षकल्पः एव आसीत्, यतो हि सः स्त्रीशिक्षायाः प्रबलः समर्थकः आसीत्। अतः सावित्र्याः मनसि स्थिता अध्ययनाभिलाषा उच्चं प्राप्तवती। अधुना शब्दार्थान् जानीमः। सः इत्यत्र तद् इति दकारान्त सर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् ज्योतिबा फुले महोदयः। अपि इति अव्ययपदम् अस्ति। भी हिन्द्यर्थः। तदानीम् इति अव्ययपदम् अस्ति। तस्मिन् काले इत्यर्थः। 13 वर्षकल्पः इत्यत्र 13 वर्षकल्प इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। 13 वर्षीयः इत्यर्थः। एव इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति। हि इति हिन्द्यर्थः। आसीत् इत्यत्र अस् धातुः लङ् लकारः प्रथमपुरुषः एकवचनं च वर्तते। था इति हिन्द्यर्थः। यतो हि इति अव्ययपदं वर्तते। यतः इत्यर्थः। सः इत्यत्र तद् इति दकारान्त सर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनं च वर्तते। अर्थात् ज्योतिबा फुले। स्त्रीशिक्षायाः इत्यत्र स्त्रीशिक्षा इति आकारान्त स्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च वर्तते। महिला शिक्षायाः इत्यर्थः। प्रबलः इत्यत्र प्रबल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। अत्यन्तः अथवा अत्यधिकः इत्यर्थः। समर्थकः इत्यत्र समर्थक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। पक्षधरः इत्यर्थः। अतः इति अव्ययपदं वर्तते। अर्थात् एतदर्थम्। सावित्र्याः इत्यत्र सावित्री इति ईकारान्तस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। सावित्री के इति हिन्द्यर्थः। मनसि इत्यत्र मनस् इति सकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च वर्तते। चित्ते इत्यर्थः। स्थिता इत्यत्र स्थिता इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। विद्यमाना इत्यर्थः। अध्ययनाभिलाषा इत्यत्र अध्ययनाभिलाषा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। अध्ययनस्य इच्छा इत्यर्थः।
उत्सम् इत्यत्र उत्स इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति, अर्थात् उद्गम भावम्। प्राप्तवती इत्यत्र प्र उपसर्गपूर्वकम् आप धातुः तवतु प्रत्ययः, प्राप्तवती इति ईकारान्त स्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। लब्धवती इत्यर्थः। अधुना प्रश्नोत्तरमाध्यमेन वाक्यस्य भावम् अवगच्छामः। आसीत् अर्थात् था इति हिन्द्यर्थः। कः आसीत्? सः आसीत्। वाक्ये सः इति पदं कस्य कृते प्रयुक्तम् अस्ति? वाक्ये सः इति पदं ज्योतिबा फुले महोदयस्य कृते प्रयुक्तम्। ज्योतिबा फुले महोदयः कति वर्षीयः आसीत्? ज्योतिबा फुले महोदयः 13 वर्षकल्पः आसीत्। ज्योतिबा फुले महोदयः कदा 13 वर्षकल्पः आसीत्? ज्योतिबा फुले महोदयः तदानीं 13 वर्षकल्पः आसीत्। वाक्ये तदानीम् इति पदस्य कः अभिप्रायः? वाक्ये तदानीम् इति पदेन तस्य विवाहसमये इति अभिप्रायः वर्तते। प्राप्तवती अर्थात् लब्धवती। का प्राप्तवती? अध्ययनाभिलाषा प्राप्तवती। अध्ययनाभिलाषा कं प्राप्तवती? अध्ययनाभिलाषा उत्सं प्राप्तवती। कीदृशी अध्ययनाभिलाषा उत्सं प्राप्तवती? स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती। कुत्र स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती? मनसि स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती। कस्याः मनसि स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती? सावित्र्याः मनसि स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती। किमर्थं सावित्र्याः मनसि स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती? यतोहि सः समर्थकः आसीत्, अतः सावित्र्याः मनसि स्थिता अध्ययनाभिलाषा उत्सं प्राप्तवती। अत्र वाक्ये सः इति सर्वनामपदं कस्य कृते प्रयुक्तम् अस्ति? अत्र वाक्ये सः इति सर्वनामपदं ज्योतिबा फुले महोदयस्य कृते प्रयुक्तम् अस्ति। ज्योतिबा फुले महोदयः कस्याः समर्थकः आसीत्? ज्योतिबा फुले महोदयः स्त्रीशिक्षायाः समर्थकः आसीत्। ज्योतिबा फुले महोदयः स्त्रीशिक्षायाः कीदृशः समर्थकः आसीत्? ज्योतिबा फुले महोदयः स्त्रीशिक्षायाः प्रबलः समर्थकः आसीत्। अधुना अग्रिमं वाक्यं पश्यन्तु। इतः परं सा साग्रहम् आङ्ग्लभाषाया अपि अध्ययनं कृतवती। 48अधिक-1800तमे ख्रीस्ताब्दे पुणेनगरे सावित्री ज्योतिबा महोदयेन सह कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत। अधुना शब्दार्थान् जानीमः। इतः इति अव्ययपदम् अस्ति। एतस्मात् इत्यर्थः। परम् इति
अव्ययपदम् अस्ति। पश्चात् इत्यर्थः। सा इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमा विभक्तिः एकवचनं च अस्ति। अर्थात् सावित्री। साग्रहम् इत्यत्र आग्रहेण सहितम् इति विग्रहः। एतत् अव्ययपदं वर्तते। दृढसङ्कल्पेन इत्यर्थः। आङ्ग्लभाषायाः इत्यत्र आङ्ग्लभाषा इति आकारान्तस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। अंग्रेजी भाषा का इति हिन्द्यर्थः। अध्ययनम् इत्यत्र अध्ययन इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। पठनम् इत्यर्थः। कृतवती इत्यत्र कृ धातुः क्तवतु प्रत्ययः कृतवती इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। अकरोत् इत्यर्थः। 48-अष्टादशशततमे इत्यत्र 48-अष्टादशशततमे इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। 48-अष्टादशशततमे इत्यस्मिन् वर्षे इति भावः। ख्रिस्ताब्दे इत्यत्र ख्रिस्ताब्द इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। अर्थात् ईसवीये शताब्दे। पुणे नगरे इत्यत्र पुणे नगर इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनं च अस्ति। पुणे नामके नगरे इत्यर्थः। सावित्री इत्यत्र सावित्री इति ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च वर्तते। सावित्री एतत् संज्ञापदम् अस्ति। ज्योतिबा महोदयेन इत्यत्र ज्योतिबा महोदय इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनं च अस्ति। सः इति अव्ययपदं वर्तते। सार्धम् इत्यर्थः। सात् इति हिन्द्यर्थः। कन्यानाम् इत्यत्र कन्या इति आकारान्तस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं च अस्ति। बालिकानाम् इत्यर्थः। कृते इति अव्ययपदं वर्तते। लिये इति हिन्द्यर्थं बोधयति। प्रदेशस्य इत्यत्र प्रदेश इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। अर्थात् राज्यस्य इत्यर्थः। प्रथमम् इत्यत्र प्रथम इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। आदिमम् इत्यर्थः। विद्यालयम् इत्यत्र विद्यालय इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। पाठशालाम् इत्यर्थः। आरभत इत्यत्र आङ् उपसर्गपूर्वकं रभ् धातुः लङ्लकारः प्रथमपुरुषः एकवचनं च वर्तते। प्रारब्धवती इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावम् अवगच्छामः। कृतवती अर्थात् अकरोत्। का कृतवती? सा कृतवती। सा
किं कृतवती? सा अध्ययनं कृतवती। सा कस्याः अध्ययनं कृतवती? सा आङ्ग्लभाषायाः अध्ययनं कृतवती। सा कथम् आङ्ग्लभाषायाः अध्ययनं कृतवती? सा साग्रहम् आङ्ग्लभाषायाः अध्ययनं कृतवती। आरभत प्रारम्भम् अकरोत्। का आरभत? सावित्री आरभत। सावित्री कम् आरभत? सावित्री विद्यालयम् आरभत। सावित्री कतमं विद्यालयम् आरभत? सावित्री प्रथमं विद्यालयम् आरभत। सावित्री कस्य प्रथमं विद्यालयम् आरभत? सावित्री प्रदेशस्य प्रथमं विद्यालयम् आरभत। सावित्री कासां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत? सावित्री कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत। सावित्री केन सह कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत? सावित्री ज्योतिबा महोदयेन सह कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत। सावित्री ज्योतिबा महोदयेन सह कस्मिन् नगरे कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत? सावित्री ज्योतिबा महोदयेन सह पुणे-नगरे कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत। कदा सावित्री ज्योतिबा महोदयेन सह पुणे-नगरे कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत? 48-18-तमे ख्रीस्ताब्दे सावित्री ज्योतिबा महोदयेन सह पुणे-नगरे कन्यानां कृते प्रदेशस्य प्रथमं विद्यालयम् आरभत। अधुना अग्रिमं वाक्यं पश्यामः। तदानीं सा केवलं 17 वर्षीया आसीत्। 51-18-तमे ख्रीस्ताब्दे अस्पृश्यत्वात् तिरस्कृतस्य समुदायस्य बालिकानां कृते पृथक्तया तया अपरः विद्यालयः प्रारब्धः। अधुना एतयोः वाक्ययोः शब्दार्थान् जानीमः। तदानीम् इति अव्ययपदं वर्तते। तस्मिन् समये इत्यर्थः। केवलम् इति अव्ययपदं वर्तते। मात्रम् इत्यर्थः। 17 वर्षीया इत्यत्र 17 वर्षीया इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति। 17 वर्षस्य इत्यर्थः। आसीत् इत्यत्र अस् धातुः लङ् लकारः प्रथमपुरुषः एकवचनं च अस्ति। थी इति हिन्द्यर्थः। अस्पृश्यत्वात् इत्यत्र अस्पृश्यत्व इति अकारान्तनपुंसकलिङ्गशब्दः पञ्चमी विभक्तिः एकवचनं च अस्ति। अर्थात् अस्पृश्यतायाः कारणात्। तिरस्कृतस्य इत्यत्र तिरस्कृत इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनं च अस्ति। वञ्चितस्य अथवा
तिरस्कारं प्राप्तस्य इत्यर्थः। समुदायस्य इत्यत्र समुदाय इति अकारान्तपुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनं च वर्तते। समूहस्य इत्यर्थः। बालिकानाम् इत्यत्र बालिका इति आकारान्तस्त्रीलिङ्गशब्दः षष्ठीविभक्तिः बहुवचनं च अस्ति। कन्यानाम् इत्यर्थः। पृथक्तया इत्यत्र पृथक्ता इति आकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तिः एकवचनं च वर्तते। भिन्नतया इत्यर्थः। तया इत्यत्र तद् इति दकारान्तसर्वनामशब्दः स्त्रीलिङ्गं तृतीया विभक्तिः एकवचनं च अस्ति, अर्थात् सावित्र्या। अपरः इत्यत्र अपर इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति, अन्यः इत्यर्थः। अपरः इति विशेषणपदं, विद्यालयः इति विशेष्यपदम् अस्ति। विद्यालयः इत्यत्र विद्यालय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति, पाठशाला इत्यर्थः। प्रारब्धः इत्यत्र प्र उपसर्गपूर्वकं रभ् धातुः क्त प्रत्ययः च अस्ति, आरम्भः कृतः इत्यर्थः। अधुना वाक्यस्य भावम् अवगच्छामः। आसीत् अर्थात् थी इति हिन्द्यर्थः। का आसीत्? सा आसीत्। सा कति वर्षीया आसीत्? सा 17 वर्षीया आसीत्। किं सा 17 वर्षीया एव आसीत्? आम्, सा केवलं 17 वर्षीया आसीत्। कदा सा केवलं 17 वर्षीया आसीत्? तदानीं सा केवलं 17 वर्षीया आसीत्। वाक्ये तदानीम् इति पदेन कः अभिप्रायः वर्तते? वाक्ये तदानीम् इति पदेन यदा सा कन्यानां कृते प्रथमं विद्यालयम् आरब्धवती तदा इति अभिप्रायः वर्तते। प्रारब्धः अर्थात् आरम्भः कृतः। कः प्रारब्धः? विद्यालयः प्रारब्धः। कीदृशः विद्यालयः प्रारब्धः? अपरः विद्यालयः प्रारब्धः। कया अपरः विद्यालयः प्रारब्धः? तया अपरः विद्यालयः प्रारब्धः। कथं तया अपरः विद्यालयः प्रारब्धः? पृथक्तया तया अपरः विद्यालयः प्रारब्धः। तया कासां कृते पृथक्तया अपरः विद्यालयः प्रारब्धः? तया पृथक्तया बालिकानां कृते पृथक् अपरः विद्यालयः प्रारब्धः। तया कस्य बालिकानां कृते पृथक्तया अपरः विद्यालयः प्रारब्धः? तया समुदायस्य बालिकानां कृते पृथक्तया अपरः विद्यालयः प्रारब्धः। कीदृशस्य समुदायस्य बालिकानां कृते तया पृथक्तया अपरः विद्यालयः प्रारब्धः? तिरस्कृतस्य समुदायस्य बालिकानां कृते तया पृथक्तया अपरः विद्यालयः प्रारब्धः। कस्मात्
तिरस्कृतस्य समुदायस्य बालिकानां कृते तया पृथक्तया अपरः विद्यालयः प्रारब्धः। अस्पृश्यत्वात् तिरस्कृतस्य समुदायस्य बालिकानां कृते तया पृथक्तया अपरः विद्यालयः प्रारब्धः। अस्पृश्यत्वात् तिरस्कृतस्य समुदायस्य बालिकानां कृते तया कदा पृथक्तया अपरः विद्यालयः प्रारब्धः? 1518 ख्रीस्ताब्दे अस्पृश्यत्वात् तिरस्कृतस्य समुदायस्य बालिकानां कृते तया पृथक्तया अपरः विद्यालयः प्रारब्धः। अधुना अग्रिमं वाक्यं पश्यामः। सामाजिककुरीतीनां सावित्री मुखरं विरोधम् अकरोत्। विधवानां शिरोमुण्डनस्य निराकरणाय सा साक्षात् नापितैः मिलिता। अधुना एतयोः वाक्ययोः शब्दार्थान् जानीमः। सामाजिककुरीतीनाम् इत्यत्र सामाजिककुरीति इति इकारान्तस्त्रीलिङ्गशब्दः षष्ठीविभक्तिः एकवचनं च वर्तते। सामाजिककुरीतियों का इति हिन्द्यर्थः। मुखरम् इत्यत्र मुखर इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति, अर्थात् प्रखरवचनैः। मुखरम् इति विशेषणपदम् अस्ति। विरोधम् इति च विशेष्यपदं वर्तते। विरोधम् इत्यत्र विरोध इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति। प्रतिकारम् इत्यर्थः। अकरोत् इत्यत्र कृ धातुः लङ् लकारः प्रथमपुरुषः एकवचनं वर्तते। कृतवती इत्यर्थः। विधवानाम् इत्यत्र विधवा इति आकारान्तस्त्रीलिङ्गशब्दः षष्ठीविभक्तिः बहुवचनं च वर्तते। मृतपतीनाम् इत्यर्थः। विधवाओं का इति हिन्द्यर्थः। शिरोमुण्डनस्य इत्यत्र शिरोमुण्डन इति अकारान्तनपुंसकलिङ्गशब्दः षष्ठीविभक्तिः एकवचनं च अस्ति। केशकर्तनस्य इत्यर्थः। सिर्मुडाने का इति हिन्द्यर्थः। निराकरणाय इत्यत्र निराकरण इति अकारान्तनपुंसकलिङ्गशब्दः चतुर्थी विभक्तिः एकवचनं च अस्ति। साक्षात् इति अव्ययपदं वर्तते। प्रत्यक्षतः इत्यर्थः। नापितैः इत्यत्र नापित इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः बहुवचनं च वर्तते। केशकर्तकैः इत्यर्थः। मिलिता इत्यत्र मिल् धातुः क्ता प्रत्ययः मिलिता आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनं च अस्ति, अर्थात् मिलितवती इत्यर्थः। अधुना प्रश्नोत्तरमाध्यमेन वाक्यस्य भावम् अवगच्छामः। अकरोत् अर्थात् कृतवती। का अकरोत्? सावित्री अकरोत्। सावित्री किम् अकरोत्? सावित्री विरोधम् अकरोत्। सावित्री कीदृशं विरोधम् अकरोत्? सावित्री मुखरं विरोधम् अकरोत्। सावित्री कासां मुखरं विरोधम् अकरोत्? सावित्री
सामाजिककुरीतीनां मुखरं विरोधम् अकरोत्। मिलिता अर्थात् मिलितवती। का मिलिता? सा मिलिता। सा कैः मिलिता? सा नापितैः मिलिता। सा कथं नापितैः मिलिता? सा साक्षात् नापितैः मिलिता। सा साक्षात् नापितैः किमर्थं मिलिता? निराकरणाय सा साक्षात् नापितैः मिलिता। कस्य निराकरणाय सा साक्षात् नापितैः मिलिता? शिरोमुण्डनस्य निराकरणाय सा साक्षात् नापितैः मिलिता। कासां शिरोमुण्डनस्य निराकरणाय सा साक्षात् नापितैः मिलिता? विधवानां शिरोमुण्डनस्य निराकरणाय सा साक्षात् नापितैः मिलिता। मित्राणि, एतावता अस्माभिः 11 पाठस्य द्वितीयः भागः पठितः। पाठस्य अग्रिमे भागे पुनः मिलामः। धन्यवादः।